मध्यप्रदेशस्य सर्वेषु त्रिंशदधिकद्विशतासनेषु मतदानम् अद्य नरेन्द्र सिंह तोमरः, शिवराज सिंह चौहानः, कमलनाथः, नरोत्तम मिश्रः, प्रह्लाद पटेल इत्येतान् समेत्य नैकेषां नेतॄणां भाग्यं परीक्षमाणम्। छत्तीसगढ़े विधानसभा निर्वाचनस्य द्वितीय चरण सम्बद्धानां सप्तत्यासनानां कृते अपि जायते अद्य मतदानम्। निर्वाचन संगरे तत्र अष्टपञ्चाशदधिक नवशत प्रत्याशिनः सन्ति। दिसंबर मासस्य तृतीये दिनांके सम्मुखम् आगच्छेत् मतदान परिणामः। अथ राजस्थाने पञ्चविंशति विधानसभासनार्थं, तेलंगाना राज्ये च त्रिंशत् विधानसभासनार्थं सर्वैः विशेष प्रचारकैः स्वस्व पूर्ण सामर्थ्यमस्ति योजितम्। अमित शाहः अजमेर नगरे अथ राहुल गांधीः तेलंगाना राज्ये अनेकत्र जनसभाः संबोधयतः अद्य। प्रधानमंत्री नरेन्द्र मोदी अद्य द्वितीयस्य वॉयस ऑफ ग्लोबल साउथ समिट इत्यस्य उद्घाटन सत्रस्य कुर्यात् अध्यक्षतां। G20 इत्यस्य भारतीय अध्यक्षतायां प्राप्तानां महत्वपूर्ण परिणामानां संविभाजने स्यात् आधिक्येन अवधानम्। वाराणसीय न्यायालये अद्य ASI इत्येतत् ज्ञानवापी परिसरस्य सर्वेक्षणाय प्रतिवेदनं विदध्यात्। न्यायालयेन जुलाई मासस्य एकविंशे दिनांके ASI इत्येतस्मै परिसरस्य सर्वेक्षणाय दत्तः आसीत् आदेशः। मालदीवस्य नवनिर्वाचितस्य राष्ट्रपतेः डॉ. मोहम्मद मुइजू इत्यस्य शपथग्रहणसमारोहः अद्य। केन्द्रीयमंत्री किरण रिजिजुः कुर्यात् भारतस्य प्रतिनिधित्वम्। ऑस्ट्रेलिया दलं क्रिकेट क्रीडायाः अन्तिमचक्रे प्रविष्टम् अभवत्। रोमांचके उपांत्यचक्रे दक्षिण अफ्रीका दलं त्रिस्तोभैः पराजितम्। रविवासरे स्यात् भारतीय दल विरुद्धं सम्मुखं ऑस्ट्रेलिया दलम्। अभिवादये, अहमस्मि नीतीश भारद्वाजः, अत्र भवतां स्वागतम् एतस्मिन् GT न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। मध्यप्रदेशस्य सर्वेषु त्रिंशदधिकद्विशतासनेषु मतदानं प्रारब्धमस्ति। मतदानं प्रातः सप्तवादनतः सायं षड्वादनपर्यन्तम् आयोज्येत। बालाघाट जनपदस्य बैहर, लांजी, परसवाडा इत्येतेषु विधानसभासनेषु अथ च मण्डला डिण्डौरी जनपदयोः केषुचित् मतदानकेन्द्रेषु अपराह्ने त्रिवादनपर्यन्तमेव मतदानम् अनुष्ठितं स्यात्। द्विपञ्चाशदधिकद्विशतसंख्याकाः महिलाः समेत्य सार्ध द्विसहस्रतः अधिकाः प्रत्याशिनः निर्वाचनसङ्गरे सन्ति। राज्यस्य मुख्याकर्षणभूतेषु विधानसभासनेषु शिवराजसिंह चौहानस्य बुदनी विधानसभासनं, छिन्दवाडातः कमलनाथस्य छिन्दवाडा विधानसभासनं, केन्द्रीयमन्त्रिणः नरेन्द्रसिंह तोमरस्य दिमनी विधानसभासनं, नरोत्तम मिश्रस्य दतिया विधानसभासनम् अथ अन्यानि विधानसभासनानि सन्ति। केन्द्रीयबलानां सप्तशतसमवायाः अथ लक्षद्वयसंख्याकाः आरक्षिणः सुरक्षायै नियोजिताः सन्ति। मध्यप्रदेशे प्रथमवारं 170,300 मतदानकेन्द्राणां निभालनस्य दायित्वमपि युवभ्यः दत्तमस्ति। अत्र महिलाभिः चालिताः 5,000 संख्याकानि मतदानकेन्द्राणि, विकलाङ्गैः निभालितानि 83,100 मतदानकेन्द्राणि च सन्ति। एतानि अतिरिच्य 3,000 समादर्श मतदानकेन्द्राणि, 60 संख्याकानि पर्यावरणानुकूलानि अर्थात् हरितमतदानकेन्द्राणि अपि निर्मितानि सन्ति। छत्तीसगढ़राज्ये विधानसभानिर्वाचनस्य द्वितीयचरणस्य सप्तत्यासनेषु अद्य मतदानं भवेत्। अस्मिन् चरणे आहत्य 85,900 संख्याकाः प्रत्याशिनः निर्वाचनरणे सन्ति। एतेषु मुख्यमंत्री भूपेश बघेलः, विधानसभाध्यक्षः चरणदास महन्तः, उपमुख्यमंत्री TS सिंहदेवः, भाजपा प्रदेशाध्यक्षः अरुण सावः, विपक्षस्य नेता नारायण चन्देलः, केन्द्रीय राज्यमंत्री रेणुका सिंहः च प्रमुखाः सन्ति। आहत्य 33,000 अष्टशतोत्तर 11,000 मतदानकेन्द्राणि निर्मितानि सन्ति। एतेषु 27,700 मतदानकेन्द्रेषु महिला मतदानकर्मिण्यः सन्ति। निर्वाचनस्य परिणामः
दिसंबर मासस्य तृतीय दिनांके उद्घोषयिष्यते। राजस्थान विधानसभा निर्वाचनानि आलक्ष्य सज्जताः तीव्रीभूताः। सर्वाणि राजनीतिक दलानि पूर्णबलेन निर्वाचन प्रचारे संलग्नानि सन्ति। अस्यां श्रृंखलायाम् अद्य केन्द्रीय गृहमंत्री भाजपा दलस्य वरिष्ठ नेता अमित शाहः सायं अजमेर नगरे जनसभाः संबोधयेत्। अमित शाहस्य प्रथम जनसभा सायं चतुर्वादने अजमेरस्य विजयनगरे भवेत्। तत्रैव प्रायः सपाद पंचवादने अजमेरस्य एव नसीराबादे जनसभां संबोधयेत्। ततः सार्ध षड्वादने प्रदर्शनयात्रां कुर्यात्। तेलंगाना राज्ये कांग्रेस दलस्य पूर्वाध्यक्षः राहुल गांधी अद्य जनसभां संबोधयेत्, पदयात्रां च कुर्यात्। राहुलस्य प्रथम जनसभा पिनापाका क्षेत्रे भवेत्। पिनापाकातः सः नरसंपेट क्षेत्रं गच्छेत्, तत्र विभिन्न कार्यक्रमेषु सम्मिलितः स्यात्। ततः च सः वारंगले पदयात्रां अपि कुर्यात्। प्रधानमंत्री नरेंद्र मोदी अद्य प्रातः दशवादने द्वितीयस्य वॉइस ऑफ ग्लोबल साउथ समिट इत्याख्यस्य वैश्विक दक्षिण शिखर स्वरस्य उद्घाटन सत्रे नेतृत्वं कुर्यात्। भारतम् आभासीय माध्यमेन शिखर सम्मेलनस्य आतिथ्यं कुर्वदस्ति। उद्घाटन सत्रस्य अनन्तरं चत्वारि समानांतर मंत्रिसत्राणि आयोजितानि भवेयुः। एतेषु विदेश कार्य शिक्षाविद पर्यावरण मंत्रिभिः सह आयोज्यमानानि सत्राणि भवेयुः। अपराह्णे चतुर्वादने अपि समानान्तर मंत्रिसत्राणाम् अनुष्ठानं भवेत्। उद्घाटनपरस्य नेतृसत्रस्य विषयः एकत्र सर्वेषां विकासाय समेषां विश्वासेन सह अस्ति। अथ समापनं नेतृसत्रस्य विषयः च वैश्विकदक्षिणं भविष्याय एकत्र इति अस्ति। तावत् भारतस्य अध्यक्षतायाः समये विभिन्नेषु G20 सम्मेलनेषु प्राप्तानां प्रमुखपरिणामानां वैश्विक दक्षिणदेशैः सह संविभाजनं शिखर सम्मेलनस्य एतस्य केन्द्रे भवेत्। पूर्वदिशि प्रशान्तद्वीपात् पश्चिमदिशि लैटिन अमेरिका पर्यन्तं विश्वस्य सर्वे देशाः अत्र भागं गृह्णन्ति इति विशेषः। अस्मिन् वर्षे जनवरी मासे एव भारतेन आभासीय माध्यमेन वैश्विक दक्षिण स्वराख्यस्य शिखर सम्मेलनस्य उद्घाटनस्य आतिथ्यं कृतमासीत्। एषा अद्वितीया परिकल्पना वैश्विक दक्षिणतः सपादैकशतदेशान् एकत्र आनयत् यत् ते स्वदृष्टिं प्राथमिकताश्च एकस्मिन् मञ्चे संविभाजितवन्तः। G20 शिखरसम्मेलनस्य अध्यक्षकाले भारतेन एतत् सुनिश्चितं कर्तुं कार्यं कृतं यत् वैश्विकदक्षिणस्य चिन्तानां यथायोग्यं संज्ञानाम् अवाप्तं स्यात्, अथ च तथा च अत्यन्तं विकटानां वैश्विकाह्वानानां समाधानन्वेषणाय वैश्विकदक्षिणस्य प्राथमिकताः समुचितरूपेण अवधानिकेन्द्रे भवेयुः इति। विदेशमन्त्रालयस्य प्रवक्ता अरिन्दम बाग्ची इत्यसौ द्वितीयस्य वॉयस ऑफ ग्लोबल साउथ इत्याख्यस्य शिखरसम्मेलनस्य आरम्भात् पूर्वं यः महत्वपूर्णं वैश्विकघटनाक्रमं विज्ञापितवान्। Just say, as a result of the fighting, I think it's called Rikhadwar area. It's opposite Zokhwathar on the India-Myanmar border in Mizoram, in the Chin state of Myanmar. There has been movement of Myanmar nationals to the Indian side. We are deeply concerned with such incidents close to our border. Our position on the ongoing situation in Myanmar is very clear. We want cessation of the violence and resolution of the situation through constructive dialogue. We reiterate our call for return of peace, stability and democracy in Myanmar. Etat atiricha Arindam Bagchihi Gaza sangharsh vishaye api bharatasya paksham prastutavan. Not about one specific facility. This is the issue is not about one facility or a specific facility. India has always underlined the need for civilian casualties to be avoided, for humanitarian law to be observed, and of course to encourage any efforts to provide humanitarian relief to those caught in the conflict. We have also on a larger issue talked about efforts to de-escalate the situation, deliver humanitarian assistance, our concern at the humanitarian increasing civilian toll, how India had sent I think 38 tons of humanitarian relief material. We are looking to send more assistance.
We are also condemned strongly the horrific terrorist attack on October 7th and our zero tolerance for terrorism and the need for immediate and unconditional release of the hostages. भारतीय पुरातत्व सर्वेक्षणस्य दलम् अद्य ज्ञानवापी परिसर सम्बद्धं प्रायः मासत्रयावधिं यावत् जातं वैज्ञानिक सर्वेक्षणपरं प्रतिवेदनं वाराणसी न्यायालये समुस्थापयेत्। ध्यातव्यमस्ति यत् एषः विषयः सर्वेषाम् अवधानकेन्द्रे अस्ति, विशेषतः सम्प्रदायद्वयस्य जनाः एतेन सम्बद्धं प्रतिवेदनं प्रतीक्षमाणाः एव। ध्यातव्यमस्ति यत् वाराणसीय न्यायालयेन ईषमः जुलाई मासस्य 21 दिनाङ्के एव भारतीय पुरातत्व सर्वेक्षणाय एतस्य परिसरस्य सर्वेक्षणादेशः प्रदत्तः आसीत् इति। मालदीवस्य नवनिर्वाचितः राष्ट्रपतिः डॉक्टर मोहम्मद मुइज़ु शपथं स्वीकरिष्यति। तस्य शपथग्रहण समारोहे केन्द्रीय पृथ्वी विज्ञान मंत्री किरेन रिजिजुः भारतस्य प्रतिनिधित्वं कुर्यात्। उद्घाटन समारोहे षड् देशानां गणमान्याः भागग्रहणं करिष्यन्ति। केन्द्रीय मंत्री किरेन रिजिजु निवर्तमान राष्ट्रपतिना इब्राहिम मोहम्मद सोलिह इत्यनेन सह मिलितवान्। अपि च गतवर्षेषु विकसिते भारत मालदीवयोः द्विपक्षीय संबंधे चर्चां कृतवान्। डॉक्टर मुइज़ु सितंबर मासे आयोजिते निर्वाचने निवर्तमान राष्ट्रपतिं सोलिहं पराजितवान् आसीत्। ऑस्ट्रेलिया दलम् आईसीसी विश्व चषक प्रतियोगितायाः अंतिम चक्रे प्रविष्टवत्। स्पर्धायां ह्यः दक्षिण अफ्रीका दलेन पर्णकं विजित्य आदौ क्रीडितुं निर्णयः स्वीकृतः। तावत् ऑस्ट्रेलिया दलाय जेतुं 13,200 धावनांकानां लक्ष्यम् आसीत्। रोमांचपूर्णे उपांत्य चक्रे ऑस्ट्रेलिया दलेन दक्षिण अफ्रीका दलं 30 पुरस्सरं पराजितवत्। अंतिम चक्रे ऑस्ट्रेलिया दलस्य सामुख्यं रविवासरे भारतेन समं भवेत्। आस्थायाः सूर्योपासनायाः सूर्यषष्ठी पर्व अद्य स्नानात् परं भोजनेन सह आरब्धं भवेत्। षष्ठी पर्व समाचरन्त्यः महिलाः कस्यामपि नद्यां, तडागे, अन्यस्मिन् कस्मिन्नपि जलाशये स्नानं विहाय अस्य पर्वणः आरम्भं कुर्वन्ति। इतः पूर्वं गृहेषु स्वच्छतादिकं समाचर्यते। षष्ठीपर्वणः द्वितीयदिवसात् परं दिवसद्वयं यावत् भगवते भास्कराय अर्घ्यं समर्प्यते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। समाज की बेड़ियां तोड़कर